अरिष्टतातये फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पति प्रसोदास्तानो मुञ्चन्त्वगोहसः ओषधयः सोमराज्ञे प्रविष्टा पृथिवीमनो तासान्तमस्युत्तमा प्रणो जीवातवे सुवा वदन्तिरवदन्दिव ओषधयः परे यञ्जीवमश्नवामहै न सरिष्याति पूरुषः चेदमुपसृण्वन्ति याश्च दूरम् वरागदा इह सङ्गत्यदाः सर्वा अस्मै सन्दत्त भेषजो आवोरिषत्खनिता यस्मै चाहम् खनामिवः विपश्चतुष्पदस्माकगो सर्वमस्मना दुरम् या ओषधयः सोमराज्ञे ओषधयः संवदन्ते सोमेन सह राज्ञा तस्मै करोति ब्राह्मणस्तको राजन् पारयामसि। ॐ पुष्पावते प्रसोवते फलनेन फला उदा अश्वा इव सजित्वरेर्वीरुधः पारयिष्णवः। ॐ मधुवातारुदायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः। मधुमधु।